अथ 15अधिकशततमः सर्गः। ततो निक्षिप्य मातृस्ता अयोध्यायाम् दृढव्रतः भरतः शोकसन्तप्तो गुरूनिदमथाब्रवीत्। नन्दिग्रामम् गमिष्यामि सर्वानामन्त्रयेऽत्र वः। तत्र दुःखमिदम् सर्वम् सहिष्ये राघवम् विना। गतश्चाहो दिवम् राजा वनस्थः स गुरुर्मम। रामम् प्रतीक्षे राज्याय स हि राजा महायशाः। एतच्छ्रुत्वा शुभम् वाक्यम् भरतस्य महात्मनः। अब्रुवन्मन्त्रिणः सर्वे वसिष्ठश्च पुरोहितः। सुभृशम् श्लाघनीयम् च यदुक्तम् भरत त्वया। वचनम् भ्रातृवात्सल्यादनुरूपम् तवैव तत्। नित्यम् ते बन्धुलुब्धस्य तिष्ठतो भ्रातृसौहृदे। मार्गमार्यम् प्रपन्नस्य नानुमन्येत कः पुमान्। मन्त्रिणाम् वचनम् श्रुत्वा यथाभिलषितम् प्रियम्। अब्रवीत् सारथिम् वाक्यम् रथो मे युज्यतामिति। प्रहृष्टवदनः सर्वा मातृः समभिभाष्य च। आरुरोहरथम् श्रीमान् शत्रुघ्नेन समन्वितः। आरुह्यतु रथम् क्षिप्रम् शत्रुघ्नभरताबुभौ। ययतुः परमप्रीतौ हृतौ मन्त्रिपुरोहितैः। अग्रतो गुरवः सर्वे वसिष्ठप्रमुखा द्विजाः। प्रययोः प्राङ्मुखाः सर्वे नन्दिग्रामो यतो भवेत्। बलम् च तदनाहूतम् गजाश्वरथसङ्कुलम्। प्रययौ भरते याते सर्वे च पुरवासिनः। रथस्थः स तु धर्मात्मा भरतो भ्रातृवत्सलः। नन्दिग्रामम् ययौ तूर्णम् शिरस्यादाय पादुके। भरतस्तु ततः क्षिप्रम् नन्दिग्रामम् प्रविश्य सः। अवतीर्य रथात् तूर्णम् गुरूनिदमभाषत। एतद्राज्यम् मम भ्रात्रा दत्तम् सन्न्यासमुत्तमम्। योगक्षेम वहे चेमे पादुके हेमभूषिते। भरतः शिरसा कृत्वा सन्न्यासम् पादुके ततः। अब्रवीद्दुःखसन्तप्तः सर्वम् प्रकृतिमण्डलम्। छत्रम् धारयत क्षिप्रमार्यपादाविमौ मतौ। आभ्याम् राज्ये स्थितो धर्मः पादुकाभ्याम् गुरोर्मम। भ्रात्रा तु मयि सन्न्यासो निक्षिप्तः सौहृदादयम्। तमिमम् पालयिष्यामि राघवागमनम् प्रति। क्षिप्रम् संयोजयित्वा तु राघवस्य पुनः स्वयम्। चरणौ तौ तु रामस्य द्रक्ष्यामि सह पादुकौ। ततो निक्षिप्तभारोऽहम् राघवेण समागतः। निवेद्य गुरवे राज्यम् भजिष्ये गुरुवर्तिता। राघवाय च सन्न्यासम् दत्त्वे मे वरपादुके। राज्यम् चेदमयोध्याम् च धूतपापो भवाम्यहम्। अभिषिक्ते तु काकुत्स्थे प्रहृष्टमुदिते जने। प्रीतिर्मम यशश्चैव भवेद्राज्याच्चतुर्गुणम्। एवम् तु विलपन् दीनो भरतः स महायशाः। नन्दिग्रामे करोद्राज्यम् दुःखितो मन्त्रिभिः सह। सवल्कलजटाधारी मुनिवेशधरः प्रभुः। नन्दिग्रामे वसद्धीरः स सैन्यो भरतस्तदा। रामागमनमाकाङ्क्षन् भरतो भ्रातृवत्सलः। भ्रातुर्वचनकारी च प्रतिज्ञापारगस्तदा। पादुके त्वभिषिच्याथ नन्दिग्रामे वसत्तदा। सवालव्यजनम् छत्रम् धारयामास स स्वयम्। भरतः शासनम् सर्वम् पादुकाभ्याम् निवेदयन्। ततस्तु भरतः श्रीमानभिषिच्यार्यपादुके। तदधीनस्तदा राज्यम् कारयामास सर्वदा। तदा हि यत्कार्यमुपैति किञ्चिदुपायनम् चोपहृतम् महार्हम्। स पादुकाभ्याम् प्रथमम् निवेद्य चकार पश्चाद्भरतो यथावत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 15अधिकशततमः सर्गः।